வாராகி மெய் அன்பர்களுக்கு ஸ்ரீ மகாவாராகியம் உபாசகர்கள் ஐந்தாவது தலைமுறையினர் ஐந்தாவது தலைமுறை பாரம்பரிய ஜோதிடர்களின் அன்பான வணக்கங்கள் ஸ்ரீ ஆதிவாராகி ஸ்ரீ ஆதிவாராகி ஸ்தோத்திரத்தை தினம் பாராயணம் செய்ய அவனுக்கு அனைத்து பாவங்களும் மற்றும் ஐந்து விதமான பாவங்களும் விலகும் தாரித்யம் அவனை விட்டு விலகும் சத்துருக்கள் துக்கம் நோய் துன்பங்கள் அபமிர்த்து கோளாறுகள் விலகும் தீர்க்க ஆயுள் உண்டாகும் எடுத்த காரியங்களில் வெற்றியும் எதிலும் பயமும் தோன்றாது அவன் விரும்பியது அனைத்தும் கிடைக்கும் ஸ்ரீ ஆதிவாராகி ஸ்ரோத்ரம் தேவி உமோஸ்து தேவி பாராகி ஜகைபிணி ஜய பாராகி விஸ்வேசி ्यवाराहि नमः वराखमुहि वन्दे त्वाम् अन्धे अन्दिनिधे नमः सर्वदुष्टप्रदुष्टानां वाक्तं बनकरे नमः नमो स्तम्बिनिस्तम्भे त्वां जृम्भे जृम्बिनिधे नमः वृन्धे रुन्दिनि वन्दे त्वाम् नमो देवेसि मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रते नमः बाह्वो स्तम्भनकरीं वन्दे जिह्वा स्तम्भनकारिणीं स्तम्भनं गुरुशत्रूणां गुरुमे शत्रूनासनं शीघ्रं वश्यं च गुरुमे याग्नौ वाकात्मिकासिता तडदुष्टयरूपे त्वं शरणं सर्वदा पचे उमात्मिके पट्रूपेण जय आज्ञानने शिभे देखि मे सकलान् कामान् वाराही जगदीश्वरी नमस्तुभ्यं नमस्तुभ्यम् నమస్తుభ్యం నమో నమ వరాహముఖ్యై విద్హే హడహర్తాయీమే సన్హో వారాహి ప్రచోదయాత్ శ్రీ ఆదివారాహి స్తోత్రం దేవీ ఉవాచ నమోస్ దేవి వారాహి జఘస్వూపిణీ జయ పారాహి విశ్వీ ्यवाराहि नमः वराखमुहि वन्दे त्वाम् अन्धे अन्दिनिधे नमः सर्वदुष्टप्रदुष्टानां वाक्तं बनकरे नमः नमो स्तम्बिनिस्तम्भे त्वां जृम्भे जृम्बिनिधे नमः वृन्धे रुन्दिनि वन्दे त्वाम् नमो देवेसि मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रते नमः बाह्वो स्तम्भनकरीं वन्दे जिह्वा स्तम्भनकारिणीं स्तम्भनं गुरुमे गुरु शत्रुनासनं शीघ्रं वश्यं च गुरुमे याग्नो वाकात्मिकासिता षड्दुष्टयरूपे त्वं शरणं सर्वदा भजे उमात्मिके पट्रूपेण जय आज्ञानने शिभे देहि मे सकलान् कामान् वाराही जगदीश्वरी नमस्तुभ्यं नमस्तुभ्यम् నమస్సు నమో నమ వరాహముఖ్యై విద్హే హడహర్త ధీమహి సన్హో వారాహి ప్రచోదయాత్ శ్రీ ఆదివారాహి స్తోత్రం దేవి ఉవాచ నమోస్ దేవి వారాహి జఘై స్వారస్వూపిణీ జయ వారాహి విశ్వసీ क्यवाराहि नमः वराहमुहि वन्दे त्वाम् अन्धे अन्दिनिधे नमः सर्वदुष्टप्रदुष्टानां वाक्तं बनकरे नमः नमो स्तम्बिनिस्तम्भे त्वां जृम्भे जृम्बिनिधे नमः वृन्धे रुन्दिनि वन्दे त्वाम् नमो देवेसि मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रते नमः बाह्वो स्तम्भनकरीं वन्दे जिह्वा स्तम्भनकारिणीं स्तम्भनं गुरुमे गुरु मे शत्रुणासनं शीघ्रं वश्यं च गुरुमे याग्नौ वाकात्मिकासिता तडदुष्टयरूपे त्वं शरणं सर्वदा पचे उमात्मिके पट्रूपेण जय आज्ञानने शिभे देखिमे सकलान् कामान् वाराहि जगदीश्वरी नमस्तुभ्यं नमस्तुभ्यम् నమస్తుభ్యం నమో నమ పరాహ ముఖ్యై విద్హే హడహర్తాయీమే సంహో వారాహి ప్రచోదయాత్ శ్రీ ఆదివారాహి స్తోత్రం దేవి ఉవాచ నమోస్ దేవి వారాహి జఘస్వూపిణీ జయ పారాహి విశ్వేషి व्यवाराहि नमः वराखमुहि वन्दे त्वाम् अन्धे अन्दिनिधे नमः सर्वदुष्टप्रदुष्टानां वाक्तं बनकरे नमः नमो स्तम्बिनिस्तम्भे त्वां जृम्भे जृम्बिनिधे नमः वृन्धे रुन्दिनि वन्दे त्वाम् नमो देवेसि मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रते नमः बाह्वो स्तम्भनकरीं वन्दे जिह्वा स्तम्भनकारिणीं स्तम्भनं गुरुशत्रूणां गुरुमे शत्रुणासनं शीघ्रं वश्यं च गुरुमे याग्नौ वाकात्मिकासि तडदुष्टयरूपे त्वं शरणं सर्वदा पचे उमात्मिके पट्रूपेण जय आज्ञानने शिभे देखि मे सकलान् कामान् वाराही जगदीश्वरी नमस्तुभ्यं नमस्तुभ्यम् నమస్సుభ్యం నమో నమ వరాహముఖ్యై విద్హే హలహస్తయమహి సన్హో వారాహి ప్రచోదయాత్